कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्. श्रीमद् वाल्मीकि रामायणम् उत्तरकाण्डम् एकपञ्चाशः सर्ग. दुर्वासो वाक्यकथनम्. तथा संयोदितः सूतो लक्ष्मणेन महात्मना तद्वाक्यमृषिणा प्रोक्तं व्याहर्तुम् उपचक्रमे. पुरा नाम्ना हि दुर्वासा अत्रे पुत्रो महामुनि वसिष्ठस्याश्रमे पुण्ये वार्षिक्यं समुवासः. तमाश्रमं महातेजाः पिता ते सुमहायशाः पुरोहितं महात्मानं दिदृक्षुरगमत्स्वयं. स दृष्ट्वा सूर्यसङ्काशं ज्वलन्तमिव तेजसा उपविष्टं वसिष्ठस्य सव्यपार्श्वे महामुनिम्. तौ मुनितापसश्रेष्ठौ विनीतो ह्यभिवादयत्. स ताभ्यां पूजितो राजा स्वागतेनासनेन च पाद्येन फलमूलैश्च उवास मुनिभिः सह. तेषां तत्रोपविष्टानां तास्थासु मधुरा कथा. बभूवुः परमर्षीणां मध्यादित्यगते हनि. ततः कथायां कस्याञ्चित् प्राञ्जलिप्रग्रहो नृपः. उवाच तं महात्मानमत्रे पुत्रं तपोधनं. भगवन् किं प्रमाणेन मम वंशो भविष्यति. किमायुश्च हि मे राम पुत्राश्चान्ये किमायुषा. रामस्य च सुता ये स्युस्तेषामायुः कियद्भवेत्. काम्यया भगवन् ब्रूहि वंशस्यास्य गतिं मम. तच्छ्रुत्वा व्याहृतं वाक्यं राज्ञो दशरथस्य च. दुर्वासा सुमहातेजा व्याहर्तुम् उपचक्रमे. शृणु राजन् पुरा वृत्तं तदा दैवासुरे युधि. दैत्यासुरैर्भत्स्यमाना भृगुपत्नीं समाश्रिता. तया दत्ताभयास्तत्र न्यवसन्नभयास्तदा. तया परिगृहीतांस्तान् दृष्ट्वा क्रुद्धः सुरेश्वर चक्रेण शितधारेण भृगुपत्न्या शिरोहरत्. ततस्तां निहतां दृष्ट्वा पत्नीं भृगुकुलोद्वः शशाप सहसा क्रुद्धो विष्णुं रिपुकुलार्दनं. यस्मादवध्यां मे पत्नीमवधी क्रोधमूर्च्छिता. तस्मात् त्वं मानुषे लोके जनिष्यसि जनार्दन. तत्र पत्नीवियोगं त्वं प्राप्स्यसे बहुवार्षिकं. शापाभिहतचेतासः स्वात्मना भावितोऽभवत्. अर्चयामास तं देवं भृगुः शापेन पीडिता. तपसाराधितो देवो ह्यब्रवीत् भक्तवत्सला. लोकानां सम्प्रियार्थं तु तं शापं ग्राह्यमुक्तवान्. इति शप्तो महातेजा भृगुणा पूर्वजन्मनि. इहागतो हि पुत्रत्वं तव पार्थिवसत्तमा. राम इत्यभिविख्यातस्त्रिषु लोकेषु मानदा. तत्फलं प्राप्स्यते चापि भृगुशापकृतं महत्. अयोध्यायापति रामो दीर्घकालं भविष्यति. तत्र पत्नीवियोगं च दीर्घकालं गमिष्यति. सुखिनश्च समृद्धाश्च भविष्यन्त्यस्य येनुगाः. दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्ञमुपासित्वा ब्रह्मलोकं गमिष्यति. समृद्धैश्चाश्वमेधैश्च इष्ट्वा परमदुर्जया. राजवंशाश्च बहुशो बहून् संस्थापयिष्यति.
द्वौ पुत्रौ तु भविष्येते सीतायां राघवस्य तु अन्यत्र न त्वयोध्यायां सत्यमेतन्न संशया सीतायाश्च ततः पुत्रौ अभिषेक्ष्यति राघव स सर्वमखिलं राज्ञो वंशस्याह गतागतम् आख्याय सुमहातेजस्तूष्णीमासीन्महामुने तूष्णीं भूते तदा तस्मिन् राजा दशरथो मुनौ अभिवाद्य महात्मानौ पुनरायात् पुरोत्तमम् एतद्वचो मया तत्र मुनिना व्याहृतं पुरा श्रुतं हृदि च निक्षिप्तं अन्यथा तद्भविष्यति एवं गतेन सन्तापं कर्तुमर्हसि राघव सीतार्थे राघवार्थे वा दृढो भव नरोत्तमा श्रुत्वा तु व्याहृतं वाक्यं सूतस्य परमाद्भुतं प्रहर्षमतुलं लेभे साधु साध्विति चाब्रवीत् ततः संवदतोरेवं सूतलक्ष्मणयोः अस्तमर्के गते वासं केशिन्यां तावथोषतु इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् उत्तरकाण्डे दुर्वासो वाक्यकथनं नाम एकपञ्चाशः सर्गा जानकी जीवनस्मरणं जय जय राम राम।